सनातन संस्कृति संरक्षण, इस विषय को लेकर के सर्वप्रथम मैं हमारे मध्य में जो विशिष्ट अतिथि हैं आपको बुलाना चाहूँगी। उससे पूर्व 2 पंक्तियाँ कहना चाहूँगी। भूलोक का गौरव, भूलोक का गौरव प्रकृति पुण्य लीला स्थल कहाँ। भूलोक का गौरव प्रकृति का पुण्य लीला स्थल कहाँ। फैला मनोहर गिर हिमालय, फैला मनोहर गिर हिमालय और गंगा जल कहाँ। संपूर्ण देशों से अधिक किस देश का उत्कर्ष है। संपूर्ण देशों से अधिक किस देश का उत्कर्ष है। उसका की जो ऋषि भूमि है, उसका की जो ऋषि भूमि है, वह कौन भारतवर्ष है, वह कौन भारतवर्ष है। ऐसे भारतवर्ष में उत्पन्न हमारे मध्य में उपस्थित डॉक्टर आरती महोदया जी से निवेदन करूंगी कि आप आएं और इस विषय में अपने विचार उपस्थापित करें। डॉक्टर आरती शर्मा महोदया। आसासुराशी भवदङ्गवल्ली भासैव दासीकृतदुग्धसिन्धुं मन्दिस्मितैरनिन्दितन्दुं वन्दे रविन्दासनसुन्दरी त्वां, वन्दे रविन्दासनसुन्दरी त्वां। सर्वेभ्यो नमो नमः। अतिमोदावह कालः अत्यंत हर्षस्य विषयो वर्तते इयं यत् अद्य गुरुकुल आर्ष कन्या विद्यापीठ नजीबाबाद पक्षतः समायोज्यते महर्षि दयानंद द्विजन्मशती समारोह उत्सवे अस्मिन् वयं सर्वे समागताः। अतः अस्माकं सर्वेषां मिलित्वा हार्दं स्वागतम्। अस्माकं कृते अवसरं दत्तवद्भ्यः अस्य गुरुकुलस्य नीव धारायां समागतभ्यः आचार्य प्रियांवदा महोदयाभ्यः हार्दं सादरं कार्तज्ञं विनिवेदयामि यत् अस्मान् अत्र आहूत्य अस्माकं कृते उपकारं कृतवती। अतः महोदयाभ्यः सहैव महोदयायाः या कनिष्ठा भगिनी वर्तते ताभ्यः अपि धन्यवादः। एवं च अस्माकं कृते याः सर्वविध सौख्यानि उपलब्धकृतानि ताभ्यः कल्पना भगिनीभ्यः, ऋतिका भगिनीभ्यः, कनिका इत्यादिभ्यश्च हार्दाः धन्यवादः। वस्तुतः विषयो वर्तते सनातन संस्कृतेः संरक्षणम्। अत्र बहूनां बालिकानां, छात्राणां, भगिनीनां मातापितरौ आगतवन्तः। भवन्तः स्वकीयां कन्याम् अस्मिन् गुरुकुले स्थापितवन्तः, पाठयन्ति च, तासां सहयोगं कुर्वन्ति। एतदेव उदाहरणम् अस्ति, अस्माकं विशिष्टम् उदाहरणम् अस्ति सनातन संस्कृतेः संरक्षणस्य। यतोहि अस्माकं याः सनातन संस्कृतेः परम्पराः सन्ति, याः धाराः सन्ति, विचारधाराः सन्ति, ताः सर्वाः बाल्यकालतः एव यदि वयम् अस्माकं बालेषु प्रविशामः, परिचयं कारयामः, तदा एव अस्माकं बालाः अस्माकं संस्कृतिं जानीयुः। नो चेत् ते न जानन्ति। अतः अहम् एकं निवेदनं करिष्यामि यत् यदि अस्माभिः सनातन संस्कृतेः संरक्षणं करणीयं तर्हि वयम् अत्यधिकं कर्तुं न शक्नुमः, लघु लघु कार्याणि तु कर्तुं शक्नुमः। यथा अस्माकं बालाः यदा अस्मिन् संसारे आगच्छन्ति, किमर्थं वयम् अन्यानि नामानि दद्मः? वयं भगवत्कृपा आधारित नामानि दातुं शक्नुमः। अतः पूजाकर्म इत्यादिकं न विधीयते चेदपि तेन नामग्रहणा अपि अस्माकं उपकारः भवति। वयं तादृशम् अस्माकं सनातन संस्कृतेः नामानि पश्यामः हिन्दूधर्म मध्ये राम, कृष्ण, गोपाल, माधव, सीता, राधा इत्यादि प्राप्यन्ते। तथैव वयम् अपि एनां संस्कृतिम् अग्रे वर्धयितुं शक्नुमः।
तथैव च अस्माकं केवलं परिवारस्य पालनं पोषणम् एव कर्तव्यं नास्ति। परिवारेण समूहस्य निर्माणं भवति, समूहेन एव अस्माकं राज्यस्य ततः राष्ट्रस्य। अतः ये जनाः वदन्ति यत् एतद्देशप्रशुस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः, यदि पृथिव्याः सर्वे मानवाः स्वं स्वं चरित्रं शिक्षणं कर्तुम् अत्र आगमिष्यन्ति तर्हि अस्माकं चरित्रं कीदृशं भवेत् इति अस्माभिः चिन्तनीयम्। एतत् चिन्तायाः संरक्षणार्थमेव स्वामी दयानन्द महोदयः एतादृशानां संकल्पं कृतवन्तः यद् अस्माभिः आर्य समाज माध्यमेन एतादृशानां गुरुकुलानां माध्यमेन यज्ञसङ्कल्पनया च अस्माकं संस्कृतेः संरक्षणं करणीयम्। यज्ञस्य महत्त्वं को न जानाति। न केवलम् आध्यात्मिकं महत्त्वम् अस्ति, एतस्य बहुविधं वैज्ञानिकं महत्त्वम् अस्ति। 24 hours पर्यन्तम् एतस्य एकहोरात्मकयज्ञकरणेन 24 होरात्मकं वातावरणं शुद्धं भवति। एवं च यादृशी हवनसामग्र्यः वयं स्थापयामः तादृशम् एव अस्माकं रोगाणां निवारणमपि भवति। तादृशं महत्त्वम् अस्ति। कोविदपूजा सर्वविदोपरि अस्ति। कोविदपूजा सर्वविदोपि अस्ति। एतदेव अस्माकं पूजनम्, एतदेव अस्माकं कार्यम्। एतादृशेषु गुरुकुलेषु प्रारम्भः एव एतादृशयज्ञविधिना भवति। तत्र कथं न अस्माकं सनातनसंस्कृतेः संरक्षणं भवति। एकमपि वार्ताम् अत्र वक्तुं शक्नोमि यत् इतः पठित्वा यदा बालिकाः एवं च ये बालकाः अपि गुरुकुलेषु पठन्ति ते बालकाः अस्माकं विश्वविद्यालयेषु शिक्षाशास्त्रीं शिक्षा आचार्यं विधातुम् आगच्छन्ति तर्हि मम प्रीतिः तेषाम् उपरि बहुविधं भवति। यतोहि अस्माकं कृते तादृशम् अवसरं तु न प्राप्तं यत् वयं सम्पूर्ण वेदाध्ययनं कृतवन्तः। अतः महत् प्रीतिः मदीया भवति। उत्तररामचरिते एकदा मया एकः श्लोकः पठितः। शिशुर्वा शिष्या वा यदसि तत्तिष्ठतु सदा विशुद्धेरुत्कर्षस्त्वयि तु मम भक्तिं तृणयति। शिशुत्वं स्थैर्यं वा भवतु ननु वन्द्यासि जगतां गुणाः पूजास्थानं गुणेषु न च लिङ्गं न च वयः। ताः अस्माकं शिष्याः भवन्ति, छात्राः भवन्ति, तथापि अस्माकम् अपेक्षया ताः बहुविधं ज्ञानम् अर्जयित्वा आगतवत्यः। अतः अस्माकं कृते अस्माकं मनसि बहु प्रीतिः भवति। ते वेदाध्ययनं कृतवन्तः, ताः बालिकाः वेदाध्ययनं कृत्वा आगतवत्यः। अतः अहम् एकमेव निवेदनं करिष्यामि यत् एतादृशानाम् अस्माकं संस्कृतेः पोषकाणां वेदगीत महाभारत इत्यादि रामायण इत्यादि ग्रन्थानाम् अध्ययनं कृत्वा अस्माभिः सम्पूर्ण जगति एतेषां प्रचारः प्रसारश्च विधेयम्। एवं च सनातनसंस्कृतेः संरक्षणार्थम् अस्माकं याः परम्पराः सन्ति एकस्य एव वैज्ञानिकं महत्त्वम् अस्ति। अस्माभिः तिलकं धार्यते, अस्माभिः तत्र कर्धनी धार्यते, पायल धार्यते, सर्वविधम्। अत्र अस्माकं तृतीयं नेत्रं भवति। अतः तिलकधारणेन तस्य पिधानं भवति, नो चेत् कोपज्जायते अधिकं। तथैव सर्वविधम् आदौ अस्माकं ऋषयः आध्यात्मिकतया योजितवन्तः। इदानीं वयं स्वकीयां पीढीं वदिष्यामः, ते वदन्ति को वा लाभः, किमर्थं धारयामः। अतः अस्माकं तस्य वैज्ञानिकं कारणमपि जानीयात्, तस्य बोधनं करणीयात्। तदा एव ताः अपि अस्माकं सह मिलित्वा कार्यं करिष्यन्ति। वयं सर्वे मिलित्वा अस्माकं सनातनसंस्कृतेः संरक्षणं कर्तुं शक्नुमः। बाल्यकाले मया एकः श्लोकः पठितः, माता शत्रु पिता वैरी येन बालो न पाठितः न शोभते सभा मध्ये हंस मध्ये वको यथा। अग्रिमकाले भविष्यति माता शत्रु पिता वैरी येन बालो गुरुकुले न पाठितः। यतोहि अस्माकं गुरुकुलाः अपि तत्र बहु भौतिकसुखसुविधायुक्ताः अपि
इदानीम् उद्भवन्ति, अतः अस्माकं एतत् कर्तव्यमस्ति यत् अस्माभिः अपि गुरुकुलेषु सह सम्बन्धः स्थापनीयः, अस्माकं हृदयं स्थापनीयम्। एतं बहु धन्यवाद है उन सब अभिभावकों के लिए जो अपनी कन्याओं को इस गुरुकुल में पढ़ा रहे हैं, और सबसे बड़ा धन्यवाद है गुरुकुल की आचार्य श्रीमती प्रियंवदा भारती जी मैम के लिए कि आप इन सभी कन्याओं का तन मन धन से संरक्षण कर रही हैं, पोषण कर रही हैं, शिक्षण कर रही हैं, और इस आधुनिक युग में भी आप गुरुकुल परंपरा का निर्वहन करते हुए इनको अपना आश्रय प्रदान कर रही हैं। इसी के साथ हम सभी को आपने अवसर दिया, आपका बहुत बहुत धन्यवाद, और मुझे सुनने के लिए सभी श्रोताओं का बहुत बहुत धन्यवाद।